पाशं रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जन समाभासं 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 रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जन समाभासं रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। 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 नीलाञ्जन समाभासं। रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जन समाभासं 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 रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जन समाभासं। रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं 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 रविपुत्रयं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।